ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 12 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः पृषोदरादीनि यथोपदिष्टम् इति सूत्रमादाय विचारः कृतः। तत्र पृषोदरप्रकाराणि शिष्टैः यथोच्चारितानि तथैव साधूनि स्युः। कानि पदानि वा अथवा शब्दस्वरूपाणि वा। तत्र च पृषोदरादीनि इत्यत्र यः समासः अस्माभिः कृतः तत्र तस्मिन् आदिशब्दः न प्रभृतिवाचकः अपि तु प्रकारवाचकः इति तत्र चिन्तनं कृतम्। अपि च काचित् कारिका अपि तत्र पठिता यत् कथं पृषोदरादिगणे कार्याणि भवन्ति इति चेत् भवेद्वर्णागमाद्धंसः सिंहो वर्णविपर्ययात् गूढोत्मा वर्णविकृतेः वर्णनाशात् पृषोदरम् इत्यादि। नाम क्वचित् वर्णागमः भवति, क्वचित् वर्णविपर्ययः भवति, क्वचित् वर्णविकृतिः जायते, क्वचित् वर्णनाश एव अत्र भवति। अतः सा सर्वापि व्यवस्था नाम आगमो वा वर्णविपर्ययो वा वर्णविकृतिः वा वर्णनाशो वा इमा सर्वापि व्यवस्था अस्माभिः तत्र शिष्टानां प्रयोगेषु एतस्यै व्यवस्थायै यदि सूत्राणि नापि सन्ति तर्हि तानि सूत्राणि नाम सूत्राणाम् अपेक्षाम् अकृत्वा अपि अस्माभिः एते प्रयोगाः ते साधवः भवन्ति इत्येव तत्र चिन्तनीयम्। अपेक्षितस्थले तत्र वर्णागमः कर्तव्यः, अपेक्षितस्थले वर्णविपर्ययः कर्तव्यः, अपेक्षितं चेत् वर्णविकृतिः तत्र ज्ञातव्या, अपेक्षितं चेत् वर्णनाशः तत्र ज्ञातव्यः इति तत्र पृषोदरम् इति पृषदुदरं पृषोदरम् इति तत्र तलोपस्य एकम् उदाहरणम् अस्माभिः दृष्टं। पुनश्च वारी वाहकः वलाहकः पूर्वपदस्य वः उत्तरपदस्य च लत्वं भवति वलाहकः इति रूपं सिद्ध्यति इति च दृष्टं। ततः श्लोककारिका ज्ञाता, तस्य उदाहरणानि तत्र कारिकायामेव वर्तन्ते। अतः कारिकायाः अर्थम् उदाहरणं च दृष्ट्वा ततः परम् अस्माभिः वार्तिकं पठितं। दिक्शब्देभ्यः तीरस्य तारभावः नाम दिग्वाचकः शब्दः यदि कश्चन वर्तते तर्हि तस्मात् परस्य तीर इति शब्दस्य स्थाने तार इति आदेशः तत्र विकल्पेन भवति इति च अस्माभिः तत्र विशेषः कश्चन दृष्टः। ततः परं तस्य उदाहरणं दृष्टम् अस्माभिः। तत्र दक्षिणतारं दक्षिणतीरम् उत्तरतारम् उत्तरतीरम् इति एवं रीत्या उदाहरणानि दृष्टानि। ततः अग्रे इदानीम् अग्रिमम् अन्यत् वार्तिकं वर्तते। तत् वार्तिकम् अस्माभिः द्रष्टव्यं वर्तते। वार्तिकम् इत्थं भवति: दुरोदाशनाशदबध्येषु त्वमुत्तरपदादेष्टुत्वं च इति। कथं तत्र वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः। दुरः इति तत्र षष्ठीविभक्तेः एकवचनं भवति। दुरः दुर् इति रेफान्तस्य प्रादेः अनुकरणं विधाय अत्र निर्देशाय षष्ठ्यन्तता आश्रिता वर्तते। तर्हि किमुच्यते? दुरः दाशनाशदबध्येषु इति द्वितीयं पदं वर्तते, सप्तम्यन्तं सप्तमीविभक्तेः बहुवचनान्तं तद्। उत्वम् इति तृतीयं पदं वर्तते, तद् विधीयमानं प्रथमान्तं वर्तते। अग्रे उत्तरपदादेः
उत्तरञ्चैतत्पदञ्च उत्तरपदम् उत्तरपदस्य आदिः उत्तरपदादिः तस्य उत्तरपदादेः एवं विग्रहः। ततः ष्टुत्वम् इति अपि विधीयमानं प्रथमान्तं च इति अव्ययम्। समीचीनं। दाशनाशदभध्येषु इत्यत्र कथं विग्रहः कर्तव्यः इति चेत् तदेव दाशश्च तत्र व्याख्यातारं पश्यन्तु किं कथयति। इदमपि वार्तिकं तदनन्तरं विग्रहं दर्शयति, नाम विगृह्य सर्वान् शब्दान् दर्शयति अस्मिन् पदे ये शब्दाः विद्यमानाः वर्तन्ते। दुर् इत्यस्य अग्रे कथयति दाशनाशदभध्य, अथ दाशश्च नाशश्च दभश्च ध्यश्च दाशनाशदभध्याः तेषु दाशनाशदभध्येषु एवं रीत्या विग्रहः ज्ञातव्यः। कस्य? दाशनाशदभध्येषु इत्यस्य पदस्य। समीचीनं। तर्हि किमुच्यते? तर्हि वार्तिकस्य अर्थः ज्ञातव्यः। वार्तिकस्य अर्थः उच्यमानः अस्ति व्याख्यात्रा, तत् पश्यन्तु। तत्र दुर् इत्यस्य, नाम दुर् इति यः प्रादिः, तस्य दाशनाशदभध्य इत्येतेषु परेषु, नाम एते यदा परतः भवन्ति अथवा एतेषु कश्चन परतः यदा भवति तदा उत्वं, नाम दुर् इत्यस्य उत्वं भवति। उत्तरपदादेः ष्टुत्वं च, अपि च दुर् इत्यस्मात् परतः यत् उत्तरपदं वर्तते, उत्तरपदत्वेन इमे एव भवन्ति के? दाशनाशदभध्य इत्येतेषु एव भवन्ति। अतः तत्र उत्तरपदादेः ष्टुत्वं, नाम उत्तरतः यत् पदं वर्तते तस्य आद्यस्य वर्णस्य ष्टुत्वं भवति, ष्टुत्वं च वक्तव्यम् इत्यर्थः इति वार्तिकस्य अर्थः भवति इति। वयं वार्तिकस्य अर्थं विज्ञाय इदानीम् उदाहरणे प्रविशामः। उदाहरणं भवति दूडाशः इति। तर्हि तत्र विग्रहः कथं कर्तव्यः इति चेत् तत्र अग्रे वक्ष्यति, पश्यन्तु। भवन्तः मूलम् एकवारं किञ्चित् पठन्तु। दुःखेन दास्यते दूडाशः, दुःखेन नाश्यते दूणाशः, दुःखेन दम्भ्यते दूडभः। नाम एतानि उदाहरणानि अस्माभिः साधनीयानि वर्तन्ते। तत्र कथयति खल् त्रिभ्यः, नाम अत्र त्रिभ्यः, नाम एषु त्रिषु उदाहरणेषु खल् इति प्रत्ययः भवति। खल् विधायकञ्च सूत्रम् अस्माभिः अग्रे पठिष्यते। तत्र सूत्रं भवति ईषद्दुःसुषु कृच्छ्रार्थेषु खल् इति। तेन सूत्रेण खल् प्रत्ययः तत्र विधीयते। तत्र अस्तु, तर्हि दूडाशः इत्यस्यापि खल् प्रत्ययान्ततया एव अस्माभिः रूपसिद्धिः कर्तव्या वर्तते। अतः तत्र अस्माभिः नाम तत्र विग्रहः इत्थं कर्तव्यः। दुःखेन दास्यते इति दूडाशः इति। एवं खलु? तत्र दाशधातुः कश्चन अस्ति वा, तस्य एकवारम् अर्थः अस्ति द्रष्टव्यः। दाशहिंसायां, दाशृदाने, दाशहिंसायामपि अस्ति, दानार्थे अपि अस्ति। समीचीनम्। अस्तु, समीचीनं। तर्हि कथं विग्रहः? दुःखेन दास्यते इति विग्रहः। ततः तदेव दुःखार्थे अत्र दुर् इति उपपदं स्वीक्रियते। दुर् इति उपपदत्वात् दाश् इति धातोः, शकारान्तः सः धातुः, दाश् इति धातोः ईषद्दुःसुषु कृच्छ्रार्थेषु खल् इत्यनेन सूत्रेण खल् प्रत्ययः भवति। खलः अवशिष्यते। समीचीनं। तर्हि का स्थितिः जायते? दुर् दाश् दुरदाश इत्यवस्थायां तत्र नाम उपपदसमासः खलु वक्तव्यः। यदि दुःखेन दाशः इति यदि वयं विग्रहं कुर्वन्तः स्मः, ततः अग्रे अत्र
समासः प्रातिपदिकसंज्ञा सुब्लुक् किमायातं दुर् दाश् दुर्दाश इति लब्धम् अस्माकं सविधे। दुर्दाश इत्यवस्थायां प्रकृते यद् वार्तिकम् अस्माभिः अस्ति पठ्यमानं दुरोदाशनाशदबध्येषु त्वम् उत्तरपदादेः ष्टुत्वं च इत्यनेन वार्तिकेन कार्यद्वयं करिष्यते। यद् अस्माभिः वार्तिकस्य अर्थपठनवेलायां ज्ञातम् आसीत् तद् कार्यद्वयं। तेषु प्रथमं कार्यं किं, दुर् इति यद् अस्ति तस्य उत्वं विधीयते। तस्य उकारादेशः भवति। स च उकारादेशः समग्रस्य दुर् इत्यस्य स्थाने प्राप्नुवन् अलोन्त्यस्य इत्यनया परिभाषया अन्त्यस्य एव अलः स्थाने भवति। अतः दुर् इत्यत्र विद्यमानः यः रेफः तस्य रेफस्य स्थाने एव भवति। अतः दु उ सवर्णदीर्घः दूदाशः इति लब्धम्। पुनः तेनैव वार्तिकेन किमुच्यते, तस्मात् दुर् इत्यस्मात् परतः दाश् इति यः वर्तते तस्य दवर्णस्य स्थाने ष्टुत्वं भवति। तर्हि स्तुः वर्तते कः, दकारः। अतः स्तोः ष्टुना ष्टुः, अर्थात् ष्टुना ष्टुः इत्यत्र स्तोः इति अनुवर्तते खलु, स्तोः श्चुनाश्चुः इत्यतः। अतः स्तोः ष्टुना ष्टुः इति वाक्येन तत्र स्तुः वर्तते दकारः, तस्य स्थाने तथा दकारः तवर्गतृतीयः। अतः ष्टुत्वम् अर्थात् टवर्गस्य ट ठ ड तृतीयः वर्णः आगत्य तिष्ठति, स च डकारः। अतः तत्र दूडाश इति अवस्थायां सुप्रत्ययः सस्य ऋत्वे विसर्गे सति दूडाशः इति रूपं सिद्धं भवति। समीचीनम्। इदानीम् अग्रिमः प्रयोगः वर्तते। तत्र दूणाशः, यथा वार्तिके अग्रिमः शब्दः कः वर्तते, नाश इति शब्दः वर्तते, दूणाशः इति। तत्र व्याख्याता किमपि उक्तं वा? आम्, कथयति, दूडाशः दुर् दाश इति स्थिते रेफस्य उत्वे सवर्णदीर्घः इत्युच्यते। नाम अत्र एवं साधितमेव खलु अस्माभिः, दाशेर्दकारस्य ष्टुत्वेन डकारः जातम्, अग्रे दूणाश इति कथयति। अस्तु, तत्रापि विग्रहः मूले प्रदर्शितः एव, दुःखेन नाश्यते इति दूणाशः इति। तर्हि अत्रापि तदेव दुर् इति उपपदपूर्वकत्वात् नश धातुः, नश अदर्शने इति धातुः भवति खलु, नश इति धातोः णिच् प्रत्ययः आदौ क्रियते। णिचि सति नाशी इति, नाशी क्षन्तव्यः, नाशी इति इकारान्तः अर्थात् णिजन्तः धातुः अत्र साध्यते। तत्र णिचि सति अत उपधायाः इत्यनेन नश धातोः यः उपधावर्णः वर्तते अकारः, सः वृद्धिं प्राप्नोति। अतः दुर् नाशी इत्यस्मात् तर्हि ईषद्दुःसुषु कृच्छार्थेषु खल् इत्यनेन खल् प्रत्ययः भवति। समीचीनं। खल् इत्यस्य अ अवशिष्यते। अतः दुर्नाशी इत्यवस्थायां णेरनिटि इति एकं सूत्रम् अग्रे पठिष्यते। तेन णेः लोपः भवति, नाम णिच् यः कृतः तस्य लोपः भवति। अतः दुर्नाश ततः तत्र दुरनाश इति लब्धं खलु। दुरनाश इत्यवस्थायां कथयति व्याख्यातारं पश्यन्तु, इति स्थिते रेफस्य उत्वं सवर्णदीर्घः, नाम दुर् इत्यत्र विद्यमानः यः रेफः तस्य उत्वं दु उ सवर्णदीर्घः दू, नाशेर्नकारस्य ष्टुत्वेन णत्वं। तर्हि नाश इत्यस्य यः नकारः वर्तते, नाश इत्यस्य, तस्य नकारस्य स्थाने तदेव ष्टुत्वात् अन्त्यः टवर्गस्य अन्त्यः णकारः लभ्यते। अतः दूणाशः इति तत्र प्रयोगः सिद्धः भवति। दुःखेन नाश्यते अथवा क्लेशेन नाश्यते। यथा अद्यत्वे तत्र कोरोना इति वैरस् अस्ति खलु, तस्य कृते अयं प्रयोगः अतीव युक्तः।
नाम यत् क्लेशेन यस्य नाशः क्रियमाणः वर्तते अतः अयं कोरोना दूणाशः वर्तते इत्यर्थः। अस्तु, ततः अग्रिमः प्रयोगः। अग्रे वार्तिके अग्रिमः शब्दः कः पठितः? दभ इति शब्दः पठितः। तस्य विग्रहः उच्यते दुःखेन दभ्यते दूढभः इति। एवं खलु? तत्र दम्भ इति धातुः भवति, अतः तस्मात् अत्र प्रत्ययः खल् प्रत्ययः विधास्यते। विग्रहः तु करिष्यते दुःखेन दभ्यते दूढभः, नाम यस्य क्लेशेन दुःखेन वा दम्भनं कर्तुं शक्येत सः दूढभः भवति इति। तर्हि अत्रापि दुर् इति दुर् इति पूर्वकात् दम्भ इति धातुः, कीदृशः धातुः? दन्भ इति। अनुनासिकः भवति मध्ये नकारः, दन्भ इति धातोः ईषद्वस्तुषु कृच्छ्रार्थेषु खल् इति पठिष्यमाणेन सूत्रेण खल् प्रत्ययः। समीचीनम्। आम्, तर्हि तत्र खलः अनुबन्धलोपः, अकारः अवशिष्यते। तत्र दुर् दम्भ आ, तत्र दुर् दम्भ अ इत्यवस्थायां तत्र मूले कथयन्नस्ति किमपि पश्यन्तु। दुर्दम्भ इति लब्धम् अस्माकं सविधे। ततः अग्रिमं कार्यं दुर् इत्यस्य स्थाने उत्वं, तच्च अन्त्यस्य रेफस्य स्थाने दु उ दम्भ, दू दम्भ इति लभ्यते। ततः तेनैव ष्टुत्वं च दूडम्भ, एतावता किं लब्धं? दूडम्भ इति। मूले पश्यन्तु भवन्तः, दुःखेन दम्भ्यते दूडभः, ततः अग्रे किम् उक्तवान् मूले? खल् त्रिभ्यः। तत्तु अस्माभिः अवगतमेव, अस्मादपि खल् कृतः, गतयोः उदाहरणयोः अपि खल् कृतः। तदनन्तरं कथयति दम्भेर्नलोपो निपात्यते इति। दम्भः धातुः यः अत्र स्वीकृतः अस्माभिः, तस्य नाम तत्र नकारलोपः दन्भ इति धातुः भवति इति उक्तमेव किल। तस्मिन् यः नकारः वर्तते तस्य नकारस्य लोपः भवति इति। वस्तुतः दन्भ इति धातोः साक्षात् अर्थः कः तद् एकवारम् अस्ति द्रष्टव्यं। दन्भ पश्यन्नस्मि, दध दक्ष दध दभहिंसायाम् इति अस्ति। दभहिंसायाम् अस्ति, परन्तु तस्य नुमागमः भवति, एवं किल। दभहिंसायामेव भवति, परन्तु तत्र नुमः प्राप्तिः भवति, तस्य नुमः लोपः अत्र निपातनादेव अवगन्तव्यः। वस्तुतः अत्र तु साक्षात् धातोः दन्भ इत्येव गृहीतः वर्तते व्याख्यादिषु। अस्तु, तद्विशेषः दम्भेश्च इति एकं सूत्रम् अस्ति वा, वार्तिकम् अस्ति वा? भवतु, सद्यः दन्भ इत्येव धातुः भवतु। यद्यपि धातुपाठे दभहिंसायाम् इति दृश्यमानः वर्तते, नुं सहितः धातुः तत्र अथवा प्रकारान्तरेण तत्र नुमः विधानं भवति इति वा द्रष्टव्यं। परन्तु सद्यः अत्र दन्भ इति अनुनासिकयुक्तः, अर्थात् मध्ये नकारः वर्तते अस्य धातोः इत्येव चिन्तयन्तु। तत्र नुमः अत्र विशिष्टा व्यवस्था अग्रे ज्ञास्यते। अतः कथयति दम्भेः नलोपः निपात्यते, नाम दन्भ इति धातुः वर्तते, तस्मिन् भकारात् पूर्वं यः नकारः अस्ति तस्य नलोपः अपि अत्र निपात्यते। कुतः? पृषोदरादिगणपाठसामर्थ्यात्। इदं यद् वार्तिकं पठ्यमानं वर्तते तद्वार्तिकं पृषोदरादिगणकार्यस्य एव प्रपञ्चनम् अस्ति इति अग्रे वक्ष्यते। भवतु। एवं तर्हि दूढभः इति नाम नकारलोपानन्तरं दूढभ इति शब्दः सुप्रत्ययः सस्यरुत्वे विसर्गे सति दूढभः इति रूपं सिद्ध्यति। समीचीनम्। अग्रे कथयति खल् त्रिभ्य इति व्याख्यातारं पश्यन्तु।
आं पश्यन्तु अधुना अत्र साक्षात् निर्देशः कृतः अस्ति दाश्रिदाने दानार्थे भवति अणश अदर्शने तत्पूर्वमुक्तम् अण्यन्तः सः णिजन्तः स्वीकृतः दभहिंसायां समीचीनं तर्हि दभहिंसायाम् इत्येव धातुः परन्तु तस्य नुं भवति इति अत्र दभहिंसायाम् इति यदुक्तं तत्र नुं व्यवस्था तु ज्ञातव्या सा नुं व्यवस्था तु तिङन्ताधिकारे एव अस्माभिः पठिष्यते यतः तत्र दन्भुदम्भने इत्यपि धातुः श्रूयते दन्भु उदित् धातुः तत्रापि मध्ये नकारः वर्तते परन्तु तस्य अर्थः साक्षात् हिंसार्थः धातुपाठेषु न दृश्यते दम्भने इति दृश्यते पुनः एकः दम्भुदमने इत्यपि क्वचित् दृश्यमानः वर्तते दम्भु नाम तस्य मध्ये मकारः अस्ति नकारः नास्ति अतः दम्भु दमने इत्यपि क्वचित् दृश्यमानं वर्तते दभहिंसायाम् इति यदि स्वीकृतं तर्हि तत्र नुम् व्यवस्था कथं नाम मध्ये नकारः कथम् अथवा नुम् रहितः धातुः अत्र एतेन पठितः वा व्याख्यात्रा इति सर्वमपि तिङन्ताधिकारे स्पष्टीकरिष्यामः सद्यः तु अत्र मूलानुरोधेन दन्भ इति नाम अनुनासिकयुक्तः एव धातुः ग्राह्यः दन्भ इति अतः एव तत्र यदुक्तम् उपरि किं यत् दन्भेः नलोपः निपात्यते नाम तत्र वस्तुतः तत्र नकारः मूले भवति नकारात् परमेव तस्य अनुस्वारः भवति अनुस्वारानन्तरं तत्र परसवर्णत्वात् मकारः लभ्यते अतः तत्र दृश्यते यद्यपि मकारः परन्तु मूलावस्थायां तत्र नकारः एव वर्तते अतः दम्भु इति धातुः यः वर्तते अस्माभिः दम्भनार्थे पठितः सः वा धातुः अत्र ग्राह्यः इति भाति यतः तत्र दभहिंसायाम् इति पृथक्तया धातुः यः वर्तते सः क्वचित् दृश्यते क्वचिन्नापि दृश्यते एवम् अस्ति स्थितिः अतः विशेषेण कः अस्य धातोः विशेषः अथवा रहस्यम् अथवा कतिविधाः एतादृशाः धातवः सन्ति तान् धातून् सर्वान् अपि वयं तत्र अग्रे तिङन्तप्रकरणे पठिष्यामः दभविषये तत्र विचारणं करिष्यामः अस्तु सद्यः तर्हि अत्र अविशेषत्वात् दन्भ इत्येव धातुं स्वीकुर्मः तस्य च अनुनासिकलोपं तत्र पृषोदरादिगणपाठे सामर्थ्यात् अवगच्छामः क्व दूढभः इत्यस्मिन् प्रयोगे समीचीनं भवतु तर्हि कथयति इति त्रिभ्यः धातुभ्यः ईषद्दुःसुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति खल् प्रत्ययः इत्यर्थः अस्तु अग्रे कथयति ननु ङित् परकत्वाभावात् कथमिह अनिदिताम् इति न लोपः इत्यतः आह नाम दन्भ इति धातुः वर्तते खलु तत्र नाम ङित् प्रत्ययपरकत्वं नास्ति एवं खलु यतः दन्भ इत्यत्र अनुनासिकस्य लोपः यदि कर्तव्यः केन अनिदितां हलुतायाः लोपः ङित्यनङि इत्यनेन तर्हि तत्र अग्रे प्रत्ययः यः वर्तते सः कित् गित् अथवा ङित् अपेक्षितः परन्तु खल् तु कित् नास्ति ङिदपि नास्ति एवं खलु तर्हि अत्र तस्य अनुनासिकभूतस्य नकारस्य लोपः कथम् इति चेत् तदेव अस्माभिः पङ्क्तिः पठिता एव दम्भेर्नलोपः निपात्यते नाम दम्भधातुः यः वर्तते तस्य नलोपः अत्र निपात्यते इति नाम मूलतः अत्र दम्भ इत्येव धातुः स्वीकृतः वर्तते दभहिंसायाम् इति तु यः पाठः कृतः सः नुं रहितः धातुः नुं रहितः पाठः प्राक्तनपङ्क्तौ व्याख्यात्रा कृतः स्यात् अथवा प्रकारान्तरेण अत्र नुमागमव्यवस्था काचित् स्यात् परन्तु नुमागमव्यवस्था यदि स्यात् तर्हि सा अत्र वक्तव्या स्यात् नोक्ता इति कृत्वा अनुनासिकयुक्तः एषः धातुः स्वाभाव्येन मूलतः एव ग्राह्यः इति सद्यः भवतु धातुपाठे तु विस्तरेण एतद्धातुविषये अस्माभिः चिन्तनं करिष्यते समीचीनं तर्हि अग्रिमः शब्दः कः वर्तते इदानीं वार्तिके तत् पश्यामः अग्रिमः शब्दः वर्तते दाशस्य उदाहरणं दृष्टं नाशस्य दृष्टं दभस्य दृष्टं ध्य इत्यस्य तर्हि ध्य इति शब्दे परतः उदाहरणम् अस्माभिः साधनीयं वर्तते तत्र दूढ्यः इति दूढ्यः इति उदाहरणं साधनीयं दूढ्यः इत्यत्र तत्र
विशेषः नाम अत्र प्रत्ययादिकं किं स्यात् इति उक्तम् अस्ति उपरि मूले पश्यन्तु दुःखेन ध्यायति इति दूढ्यः आतश्चोपसर्गे कः इत्यनेन सूत्रेण कप् प्रत्ययः इत्यर्थः। अस्तु, अतः तदेव विग्रहः कथं दुःखेन ध्यायति इति विग्रहः। तत्र किं कथयति नाम तदेव दुःखेन ध्यायति इति तु भवति अस्माकं विग्रहः। तत्र दुर् इति उपपदपूर्वकत्वात् ध्यै चिन्तायां कः धातुः भवति ध्यै चिन्तायाम् इति धातोः तत्र कः प्रत्ययः क प्रत्ययः भविष्यति, परन्तु तत्र काचित् प्रक्रिया वर्तते। तद् अग्रिमायां पङ्क्तौ कथयन्नस्ति। व्याख्यातारं पश्यन्तु। आदौ उक्तवान् दुरध्य इति स्थिते रेफस्य उत्वं सवर्णदीर्घः धस्य ष्टुत्वेन ढत्वम् एतत् कार्यं वयं पश्चात् करिष्यामः, परन्तु अग्रिमायां पङ्क्तौ तत्र कश्चन प्रक्रियाक्रमः उक्तः अस्ति, तम् आदौ पश्यामः। किं कथयति पश्यन्तु। आतश्चेति नाम दुर् इति उपपदपूर्वकत्वात् ध्यै चिन्तायाम् इति धातुः वर्तते। तस्मात् धातोः आतश्चोपसर्गे इत्यनेन सूत्रेण कप् प्रत्ययः भवति। का स्थितिः जायते तत्र ध्यै का एवं खलु दुर्ध्यै का ततः कथयति आदे च उपदेशेशिति इति आत्वे धज्ञै इत्यत्र विद्यमानः यः आकारः वर्तते तस्य आत्वं भवति। यद्यपि आत्वम् आदौ कर्तव्यं स्यात् इति मम भाति, ततः एव आकारान्तात् धातोः अस्य कप् भविष्यति, यदा ऐ इत्यस्य स्थाने आ इति भविष्यति। अस्तु, तर्हि ऐ इति लब्धः खलु, अतः का स्थितिः जाता ऐ स्थाने आ इति जातः यदि केन सूत्रेण आदे च उपदेशेशिति इत्यनेन, तर्हि दुर् ध्या क इत्यस्य किम् अवशिष्यते क कित् अस्ति इति कृत्वा अग्रे कथयति आतो लोप इति च इत्यनेन सूत्रेण आकारस्य लोपः क्रियते। नाम ऐ इत्यस्य स्थाने यः आ आगतः तस्य लोपः किमायातं दुर्ध्य इति मेलनेन किं सिद्धं दुरध्य इति शब्दः सिद्धः। समीचीनम्। इदानीं प्राक्तनपङ्क्तिः या व्याख्यातुः वर्तते तां पश्यन्तु। वस्तुतः पूर्वम् उक्ता पङ्क्तिः अधुना वक्तव्या व्याख्यात्रा तत्र उचितक्रमानुरोधेन। अस्तु, तर्हि दुरुध्य इत्यवस्थायाम् अधुना दुरुध्य इति स्थिते रेफस्य उत्वं समीचीनं सवर्णदीर्घः दु उ ध्य दूध्य इत्यवस्थायां धस्य ष्टुत्वेन ढत्वं ध्य इत्यस्य यः धकारः वर्तते तस्य स्थाने ष्टुत्वेन ढत्वं भवति। यतः त थ द ध चतुर्थः वर्तते, अतः टवर्गस्यापि ट ठ ड ढ ढकारः अत्र आगच्छति। अतः तत्र ढ्य इति लभ्यते। दूढ्य इत्यस्मात् सु प्रत्यये सस्य ऋत्वे विसर्गे सति दूढ्यः इति रूपं सिद्धं भवति। समीचीनं। तर्हि दूढ्यः कः दूढ्यः सः यः दुःखेन ध्यायति ध्यैचिन्तायां दुःखेन यः चिन्तनं करोति। समीचीनम्। अतः ततः अग्रे अग्रिमः विचारः अस्ति। किमुच्यते व्याख्यात्रा सदेरिति। मूले किमुक्तं मूले दुःखेन ध्यायति दूढ्यः आतश्च इति कः इति तु समाप्तः। अयं विचारस्तु जातः। इदानीं वार्तिकस्थः विचारः समाप्तः। दुरोदाशनाशदबध्येषुत्वमुत्तरपदादेष्टुत्वञ्च इति तु अस्य प्रपञ्चम् इदं वार्तिकं प्रपञ्चितम्। अग्रे मूले उक्तं ब्रुवन्तः अस्यां सीदन्ति इति ब्रुसी इति उच्यमानं वर्तते। ततः अग्रे किमुच्यते ब्रुवशब्दस्य बृ आदेशः सदेरधिकरणे इट् आकृतिगणोऽयम्। अस्तु, साक्षात् सदेरिति इत्यत्र आगतः अस्ति कः व्याख्याता।
समीचीनम् अस्तु तत्तु पश्चात् पश्यामः परन्तु मूले किमुक्तं ब्रुवन्तः अस्यां सीदन्ति इति विग्रहे सति अस्माभिः ब्रुसी इति धातुः साधनीयः वर्तते समीचीनं तर्हि तत्र ब्रुवशब्दः आदौ साधनीयः स्यात् किल ब्रुवन्तः अस्यां सीदन्ति इति ब्रिसि इति तत्र विग्रहे सति तत्र कथं नाम ब्रुवन्तः इति शत्रन्तः प्रयोगः वर्तते अतः शत्रन्तः प्रयोगः तत्र नाम ब्रूधातोः शत्रुप्रत्ययः यदि क्रियते तस्य ब्रुवन् ब्रुवन्तौ ब्रुवन्तः एवं रीत्या रूपाणि भवन्ति अतः अत्र लौकिकविग्रहः कथं स्थापनीयः ब्रुवन्तः अस्यां सीदन्ति इति तु लौकिकविग्रहः अस्ति एव समीचीनं तर्हि तत्र अलौकिकविग्रहः ब्रुवत् जस् इति स्थापनीयः ब्रुवत् जस् ततः सद् धातुः अत्र स्वीकर्तव्यः एवं खलु ब्रुवत् जस् सद् इत्यवस्थायाम् अग्रे अत्र डट् प्रत्ययः वक्ष्यते मूले सः प्रत्ययः उक्तः एव नाम अधिकरणार्थे डट् प्रत्ययः भवति तर्हि ब्रुवत् जस् डट् डटः कः अवशिष्यते अवशिष्यते तत्र कथयति पश्यन्तु मूले पश्यन्तु ब्रुवच्छब्दस्य नाम ब्रुवत् इति शत्रन्तः यः शब्दः वर्तते तस्य शब्दस्य बृ इति आदेशः स्थितिः का अस्ति अस्माकं सविधे इतः पूर्वं ब्रुवत् जस् सद् धातुः अत्र स्वीकृतः वर्तते षड्लृ धातुः भवति तस्य सद् इति अवशिष्यते सद् डटः अ इति भविष्यति डट् विषये अग्रे कथयिष्यति तर्हि ब्रुवस्थाने नाम ब्रुवस् जस् सद् डट् इत्यवस्थायां सुब्लुकं कृत्वा ब्रुवत् सद् डट् इति स्थितिः लब्धा तस्यां स्थितौ मूले पङ्क्तिं पश्यन्तु ब्रुवच्छब्दस्य बृ आदेशः नाम ब्रुवत् इत्यस्य समग्रस्य स्थानेपि बृ इति आदेशः भवति का स्थितिः लब्धा बृ सद् डट् बृ सद् डट् नाम बृ आदेशः तदनन्तरं डट् विधानं कथयति यश्च मया पूर्वमेव उक्तः डट् सदेः अधिकरणे डट् नाम सद् धातोः अत्र अधिकरणार्थे डट् इति प्रत्ययः भवति तत्र कथयन्नस्ति व्याख्याता पश्यन्तु सद् धातोः अधिकरणे अर्थे डटि तर्हि का स्थितिः लब्धा डटि परतः बृ सद् अ इति स्थितिः लब्धः बृ सद् अ इत्यवस्थायां डित्वसामर्थ्यात् अभस्यापि टेर्लोपे स इति रूपं नाम डट् इति डित् अस्ति खलु अतः सद् इत्यत्र डित्वसामर्थ्यात् अभस्यापि टेर्लोपः इति एकः न्यायः अग्रे पठिष्यते अस्माभिः डिति परतः भसंज्ञा यस्य नास्ति तस्यापि लोपं करोति अतः डिति परतः सद् इत्यस्य टेः लोपः कृतः सद् इत्यस्य सद् इत्यत्र टिभागः कः अद् इति तस्य लोपानन्तरं तर्हि का स्थितिः लब्धा बृ स् अ बृस इति लब्धं टेर्लोपे स इति रूपं व्याख्यात्रा यद् उक्तं स इति रूपं अग्रे प्रक्रियां दर्शयन् अस्ति ब्रुवत् स इति स्थिते उपपदसमासे उपपदसमासः अत्र अस्ति उपपदमतिङ् इति सुब्लुकि ब्रुवच्छब्दस्य बृ आदेशे बृसशब्दात् तदेव बृसशब्दः अस्माकं सविधे लब्धः वर्तते अधुना डटादिकं विधाय टिड्ढाणयद्वयसजतग्नय इत्यादि सूत्रेण ङीपि बृस ङी बृस इ भत्वात् इकारलोपः भत्वात् अकारलोपः ब्ृसीति रूपम् इति भावः इति नाम ब्ृसी इति रूपं सिद्ध्यति इत्यर्थः नाम ब्रुवन्तः सीदन्ति अस्याम् उदाहरणस्य अर्थः कः उदाहरणस्य अयमेव अर्थः वस्तुतः ब्रुवन्तः सीदन्ति अस्याम् अर्थात् ऋषयः ये वर्तन्ते ते नाम ब्रुवन्तः
वदन्तः ऋषयः वा अथवा यः कोऽपि जनः सीदन्ति। तत्र षदृ इति धातुः, सद् इति धातुः भवति। सद् धातुः गतिविशरणादिष्वर्थेषु भवति। नाम तत्र उच्चारणादिरूपिणीं गतिं कुर्वन्ति अथवा उपदेशादिकं कुर्वन्ति ये अस्मदृषयः। यत्र अथवा यस्यां सा का सा बृसी इत्युच्यते, नाम आसनविशेषः। ऋषयः अथवा यः कोऽपि आचार्यादिः यस्मिन् आसनविशेषे उपविश्य उपदेशादिकं किमपि करोति, सः आचार्यः यस्मिन् उपविश्य, तर्हि यस्मिन् उपविश्यते तेन सः नाम कथयन् यत्र सीदति सः, सा बृसी इति उच्यते। अतः बृसी इति शब्दस्य अस्ति कश्चन विशिष्टः अर्थः। एवं किल। अतः अस्मिन् उदाहरणे अयं विशेषः अत्र ज्ञातव्यः। तदेव षड्लृगत्यर्थकः अपि वर्तते, विशरणार्थे अपि वर्तते, अवसादनार्थे अपि वर्तते। बहवः अर्थाः सन्ति, तस्यैव सद् इति अवशिष्यते। अतः तदेव उपदेशादिरूपिणीं गतिं कुर्वन्ति यस्यां ब्रुवन्तः कथयन्तः सा भवति बृसी इति। यतः अधिकरणे अत्र डट् विहितः इति। एवञ्च पश्यन्तु, अत्र ब्रुवत् शब्दस्य बृ इति आदेशः, सद् इति धातोः अधिकरणे डट् इति च प्रत्ययः। एषा सर्वापि व्यवस्था प्रषोदरादिगणपाठसामर्थ्यात् भवति। बृसी इति शब्दः अस्ति, अतः सः शिष्टैः प्रयुक्तः शब्दः अथवा पदमिदं शिष्टैः प्रयुक्तम्। अतः अस्माभिः प्रषोदरादिगणपाठसामर्थ्यादेव तत्र अपेक्षिताः व्यवस्थाः कल्पिताः अथवा कृताः। काः? ब्रुवत् शब्दस्य बृ इति आदेशः, अपि च तत्र अधिकरणे डट् च प्रत्ययः। अतः प्रषोदरादिगणे नाम अत्र ब्रुवत् इत्यस्य स्थाने बृ इति आदेशं कर्तुम् अथवा सद् धातोः डट् इति अधिकरणे डट् प्रत्ययं च कर्तुं यत्किमपि सूत्रं नास्ति, परन्तु प्रषोदरादिगणे पाठसामर्थ्यादेव इदं सिद्धं भवति इत्यर्थः। एवञ्च विशिष्टः अपि प्रयोगः अस्माभिः बृसी इति अत्र ज्ञातः। यद्यपि सर्वेपि विशिष्टाः एव प्रयोगाः अत्र सन्ति, दूडाशः, दूणाशः, तत्र दूढ्यः, दूडभः इत्यादीनि सर्वाणि रूपाणि। एवमेव अन्येषामपि शब्दानां विषये तत्र ज्ञातव्यम्। अग्रे कथयति आकृतिगणोऽयं। ततः पूर्वं व्याख्याता किमपि कथयन्नस्ति। दिक्शब्देभ्यः इत्यारभ्य, नाम दिक्शब्देभ्यस्तीरस्य तारभावः वक्तव्यः इति वार्तिकादारभ्य एतदन्तः नाम बृसी इति शब्दविचारान्तः सन्दर्भः यः वर्तते, सः सन्दर्भः कथयति अग्रे। प्रषोदरादीनि इत्यस्यैव प्रपञ्चः, नाम प्रषोदरादीनि यथोपदिष्टम् इत्यस्यैव सः प्रपञ्चः वर्तते। यद्यपि प्रषोदरादीनि यथोपदिष्टम् इति उक्ते सत्येव तत्सर्वं सिद्ध्यति, परन्तु एवं रीत्या अस्माभिः तत्र कार्याणि बोध्यानि अन्येषु अपि उदाहरणेषु यानि उदाहरणानि अथवा यानि शब्दस्वरूपाणि तत्र तावत् शिष्टैः सन्ति प्रयुक्तानि इति तत्र उच्यते। आकृतिगणोऽयम् अग्रे उच्यते। प्रषोदरादिरित्यर्थः तेन कर्तुमनाः इत्यादिसङ्ग्रहः, नाम कर्तुकामः इत्यादीनां तत्र कर्तुम् इत्यस्य मकारस्य लोपः भवति खलु, तुमुन् इति प्रत्ययः वर्तते। कर्तुं कामयते इत्यादि विग्रहे कर्तुकामः इत्यादयः प्रयोगाः सिद्ध्यन्ति। एवं कर्तुमनाः इत्यादयः प्रयोगाः सिद्ध्यन्ति, परन्तु कर्तुकामः इत्यादयः अत्र कुतः गृहीताः तत्तु चिन्तनीयं। तद् कुतः वदामि इति चेत् शेखरे अस्ति वा एकवारं पश्यामि। कर्तुकामः इति एतेन उच्यते वा अथवा शेखरस्य अनुकरणम् अस्ति वा अस्याः पङ्क्तेः इति। आकृतिगणोऽयम् दुष्टं ध्यायति इति विग्रहे कारकपूर्वाद्यण् श्रुतौ तु कप्रत्ययान्तं न स्थितः नैव। शेखरे कर्तुकामः इत्यादि विचारः नास्ति। तत्त्वबोधिनिकारः कथयति वा
आकृतिगणोऽयं तेन लुम्पेदवश्यमः कृत्ये तुं काममनसोरपि समो वा हिततयोर्मासस्य पचि युड्धयोः इत्यपि सङ्गृहीतं काशिकायाः अस्ति एषः श्लोकः काशिकायाम् अस्ति इत्यपि सङ्गृहीतं कृत्यान्ते उत्तरपदे अवश्यमः अन्तं पुमान् लुम्पेत अवश्यगन्तव्यः अवश्यसेव्यः तथा तुमः काममनसोः परतः अन्तं लुम्पेत गन्तुकामः गन्तुमनाः समोहिततयोः अन्तं वा लुम्पेत् सहितं संहितः इत्यादि अस्ति तत्र वयमग्रे पठिष्यामः तत्र वार्तिकमेव अस्ति भाष्ये पारस्करप्रभृतीनि च इति सूत्रे एव एकं वार्तिकं पठ्यते तद्वार्तिकम् अस्ति सन्तु मुनोः कामे इति कामपरतः तत्र तुमुनः यः मकारः तस्य लोपः भवति अतः भाष्ये उक्तस्य तस्य वार्तिकस्यापि प्रपञ्चनम् अत्र पृषोदरादिगणे एव एताभ्यां व्याख्यातृभ्यां क्रियमाणं वर्तते यतः साक्षात् वार्तिकमेव अस्ति तस्य वार्तिकस्य एव काशिकायाम् एवं सङ्ग्रहः कृतः अस्ति कः लुम्पेदवश्यमः कृत्ये तु काममनसोरपि समो वा हिततयोर्मासस्य पचि युड्धयोः इति काशिकायाः वार्तिकस्य स्वारस्यमिदमुक्तं परन्तु तत्र कर्तुकामः इत्यादीनां प्रयोगाणां सिद्ध्यर्थं तु तत्र सन्तु मुनोः कामे इति भाष्यादिषु तत्र वार्तिकानि पठितानि सन्ति अतः सति तस्मिन् वार्तिके अत्र पाठः नाम पृषोदरादिगणत्वात् सिद्धिः कर्तुकामः इत्यादीनां प्रयोगाणां सिद्धिः या अत्र दर्शिता वर्तते तत्र अन्तःसम्बन्धः तु ज्ञातव्यः एव स्यात् तथापि तत्र एकवारं यदि भाष्यमपि पश्यामः तत्र ज्ञायते यतः पारस्करप्रभृतीनि च इति एकं सूत्रं तत्र अयं विचारः भाष्ये चर्चितः इति मया स्मर्यते क्षन्तव्यः तत्र पारस्करप्रभृतीनि च इत्यत्र न परन्तु एतद् सूत्रं वदामि परस्पराः क्रियासातत्ये इति अस्ति एकं सूत्रं समीचीनं क्षन्तव्यः अपरस्पराः क्रियासातत्ये अवश्यं भवन्तः पश्यन्तु तत्र भाष्यम् उद्घाट्य पश्यन्तु तत्र इदं षष्ठाध्यायस्य प्रथमस्य पादस्य 44-तमं सूत्रं भवति किं 6.1.144 किं सूत्रम् अपरस्पराः क्रियासातत्ये तत्र नाम तत्र भाष्ये अहं वार्तिकं भवतां पुरतः कथयितुम् इच्छामि भाष्ये वार्तिकं पठितं सन्तु मुनोः कामे लोपो वक्तव्यः सकामः भोक्तुकामः इति तेन वार्तिकेन सिद्ध्यति एव खलु अपि च अवश्यमः कृत्वे इत्यपि तत्र अग्रिमं वार्तिकं वर्तते तर्हि एतद्द्वयस्य वार्तिकस्य तत्र दर्शनम् अस्ति एव नाम एतद्वार्तिकद्वयम् अथवा अपरस्पराः क्रिया क्षन्तव्यः किं सूत्रं अपरस्पराः क्रियासातत्ये इति सूत्रस्थम् इदं वार्तिकद्वयं यद्वर्तते तयोः स्वारस्यमेव काशिकायाम् एवम् उक्तं यत् तत्त्वबोधनिकारः कथयन्नस्ति किं लुम्पेदवश्यमः कृत्ये तुङ्काममनसोरपि समो वा हिततयोर्मासस्य पचि युड्धयोः इति तर्हि कर्तुकामः कर्तुमनाः इत्यादयः ये प्रयोगाः सन्ति तेषां प्रचोदरादिगणे तर्हि पाठस्य का अपेक्षा इति जायते जिज्ञासा यतः भाष्ये साक्षात् तत्र मलोपसाधकवार्तिकमेव पठितं वर्तते किं कस्य सम् इत्यस्य अपि च तुमुन् इत्यस्य सन्तुमुनोः कामे भवन्तः अपरस्पराः क्रियासातत्ये इत्यत्र भाष्यम् उद्घाट्य पश्यन्तु लप्स्यते तर्हि साक्षात् भाष्यकारेण अन्यत्र तस्य विधानं कृतमेव वर्तते खलु अतः पृषोदरादिगणद्वारा तस्य व्यवस्था कुतः वक्तव्या इति तत्र
एकः प्रश्नः भवति, यश्च अत्र विषयः एतेन उत्थापितः वर्तते। केन? टीकाकारेण, तत्त्वबोधिनीकारेणापि, अपि च बालमनोरमाकारेणापि तत्र आकृतिगणत्वात् तेऽपि प्रयोगाः अत्र अन्तर्भावेन साधनीयाः इति उक्तं। परन्तु काशिकाकारेणापि प्रचोदरादीनि यथोपदिष्टम् इत्यत्र अयं विचारः न विहितः। सः अपि अपरस्पराः क्रियासातत्ये इत्यत्रैव एतां कारिकां पठति। काम्? लुम्पेदवश्यमः कृत्ये तुं काममनसोरपि, नाम तुम् इति अपि च काम इत्यनयोः परतः अपि मकारः लुप्यते इति तत्र कस्यचित् अंशस्य तत्र अर्थः मया उक्तः। अतः प्रचोदरादिगणस्य आकृतिगणत्वात् तत्र अन्तर्भावः कुतः? यथा पृथक्तया वार्तिकम् अस्ति एव खलु इति तत्र अस्ति कश्चन प्रश्नः। अथवा अपरस्पराः क्रियासातत्ये इत्यत्र यानि वार्तिकानि उक्तानि तेषां वार्तिकानाम् अपि प्रचोदरादिगणे एव अन्तर्भावः कर्तव्यः इति यदुच्यते इति वा क्वचित् भाष्यकारेण अन्यत्र उक्तं वा, तदपि एकवारं द्रष्टव्यम्। अतः अस्यां व्यवस्थायां, नाम कर्तुकामाः इत्यादयः प्रयोगाः ये अत्र साधिताः अस्मिन् गणे अन्तर्भावात्, ते तु चिन्त्याः। कुतः? पृथक्तया तेषां व्यवस्थासत्वात्, परस्पराः क्रियासातत्ये इत्यत्र भाष्ये मलोपसाधकवार्तिकादीनाम् आरम्भात्। एवं यदि नाम तत्र उक्तस्य वार्तिकस्यापि कार्यं प्रचोदरादिगणप्रपञ्चनमेव, तर्हि तु तस्य वार्तिकस्य अपेक्षा का? अथवा अन्यानि अपि यानि वार्तिकानि एतावता उक्तानि सन्ति तेषां वार्तिकाणामपि कार्यं सर्वमपि प्रचोदरादिगणे एव अन्तर्भाव्यं खलु? तथा न खलु भवति। वार्तिकानां स्वकीयं कार्यम् अथवा स्वकीयं प्रयोजनम् अस्ति एव। तर्हि वार्तिकेनैव सिद्धे, किमर्थम् अत्र गणे तस्य कल्पना इति सद्यः भाति। एतदर्थं प्रौढमनोरमाग्रन्थः अपि एकवारं द्रष्टव्यः। तत्र यद्यपि कौमुद्यां कर्तुकामः इत्यादीनां प्रयोगाणां सिद्धिः नास्ति, न दर्शिता अस्ति समग्रायामपि कौमुद्यां, परन्तु तत्र प्रौढमनोरमायां काशिकायाः इदं वार्तिकम् एव उच्यते, लुम्पेदवश्यमः कृत्ये इत्यादि। परन्तु तस्य प्रौढमनोरमायां प्रचोदरादिगणे अन्तर्भावः कृतः वा अथवा अपरस्पराः क्रियासातत्ये इत्यत्रैव तत् पठितं वा इति तु द्रष्टव्यं वर्तते प्रौढमनोरमा-ग्रन्थे एव। तथापि एषः विषयः तु स्पष्टः एव यत् भाष्ये सन्तुमनोः कामे इत्यादीनां वार्तिकानां सत्त्वे किमर्थं प्रचोदरादिगणे तत्र एतेषां कल्पना कर्तव्या? वार्तिकेन साक्षात् सिद्ध्यति खलु। अतः अत्र इमौ व्याख्यातारौ एकवारम् इतोपि सूक्ष्मतया आलोडनीयौ प्रौढमनोरमादिग्रन्थान् दृष्ट्वा। अस्तु, सद्यः मम बुद्धौ ये अत्र विशेषाः आसन् ते मया भवतां पुरतः उक्ताः। इतः पश्चात् स्वाध्यायक्रमे अग्रे अग्रे यथा अस्माकम् अनुभवः वर्धिष्यते, भाष्यादीनपि ग्रन्थान् वयं सर्वान् यदा सकृद् रक्ष्यामः तदुत्तरं वक्तुं शक्ष्यामः। नैव एताभ्यां व्याख्यातृभ्याम् अत्र सम्यक् उक्तं वा असम्यक् उक्तं वा, अथवा एषापि युक्तिः तत्र विद्वद्भिः आश्रिता वर्तते वा इति द्रष्टव्यं। यतः वार्तिकं साक्षात् अस्ति एव खलु भाष्ये अपरस्पराः क्रियासातत्ये इत्यत्र। भवतु तर्हि इत्यादिसङ्ग्रहः इति व्याख्यात्रा उक्तं। भवतु नाम इदानीं वयं तत्र अग्रिमं विषयं पश्यामः। एतावता प्रचोदरादीनि यथोपदिष्टम् इति सूत्रस्थः विशेषः अस्माभिः विचारितः। इदानीं वयम् अग्रिमं सूत्रं प्रति प्रविशन्तः स्मः। अग्रिमं सूत्रं कथं भवति तद् एकवारम् अहं पठामि। तत्र इदानीम् एषः संहिताधिकारे प्रविष्टः। प्रचोदरादीनि यथोपदिष्टमिति सूत्रम् अस्माभिः कुत्र पठितम् इति चेत् 9अधिकशततमं सूत्रम् इदं। क्व अष्टाध्याय्यां प्रचोदरादीनि यथोपदिष्टं। ततः अग्रे किं सूत्रमस्ति तत्र संख्याविसायपूर्वस्य नस्याहनन्यतरस्याङ्गौ इति तु पूर्वमेव पठितम् अस्माभिः सन्धिप्रकरणे। ततश्च ढ्रलोपे पूर्वस्य दीर्घोणः इत्यपि पठितं। स हि वहोरोदवर्णस्य इति
पठिष्यते प्रायः साढ्यै साढ्वा साढेति निगमे इत्यपि पठिष्यते। अस्तु, ततः इदानीं सूत्रम् अग्रे अधिकारसूत्रं भवति संहितायाम् इति। तत्र अधिकारसूत्रं षष्ठाध्यायस्य तृतीयपादस्य चतुर्दशोत्तरशततमं सूत्रं भवति संहितायां। संहिता च का भवति इति वयं जानीमः। एवं किल, परः सन्निकर्षः संहिता इति अस्माकं परिचयः अस्ति एव। अपि च तत्र परः सन्निकर्षः संहिता इत्यत्र संहितैकपदे नित्या नित्याधातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति कारिकापूर्वकमपि अस्माभिः संहितापदार्थः तत्र सूक्ष्मतया अवगतः अस्ति। समीचीनं। कथयति अग्रे व्याख्याता किं कथयति? सुगमं नाम नास्ति अत्र क्लेशः, अधिकारसूत्रमिदं वर्तते। आं, परन्तु अयमधिकारः क्व यावत् गच्छति इत्यत्र तु कर्तव्यः अस्ति विचारः। तत्र यद्यपि एतेन नोक्तः, परन्तु अस्माभिः तत्र ज्ञातव्यः। तत्र एकं सूत्रमग्रे पठिष्यते, द्व्यचोतस्निङः 34 तत्सूत्रं। इति नैव तत्र अयम् अधिकारस्तु आपादपरिसमाप्तेः इति तत्र प्राचीनग्रन्थेषु, नाम त्रयोदशोत्तरशततमं सूत्रं खलु इदं संहितायाम्। इतः आरभ्य नाम तृतीयाध्यायस्य त्रयोदशोत्तरशततमात् सूत्रादारभ्य समाप्तिं यावत् संहितायाम् इति अधिकारः अन्तर्भवति इति। तत्त्वबोधिनकारेण अस्य क्षेत्रं किमपि उक्तं खलु, नोक्तं वा? तेन विद्या हित्वा इत्यादौ पदकारे द्विजोतस्तिङः इति दीर्घो न इत्यादि प्रयोजनान्योह्यानि। तत्र प्रयोजनमुक्तं, संहितायाम् इत्यस्य अधिकारस्य प्रयोजनम् उक्तम्। अस्माभिः या व्याख्या पठ्यमाना वर्तते तस्यां व्याख्यायां तु अत्र विशिष्य तथा सद्यः महत्प्रयोजनं नोक्तम्, अग्रे प्रयोजनम् उच्येत कदाचित्। अस्तु, भवतु। आम्, तर्हि संहितायां तत्र वृत्तिकारः किं कथयति चेत् वक्ष्यति द्विचोतस्तिङः इति विद्या हित्वा सत्पतिं शूरगोनाम् इति। नाम तदेव अवग्रहादीनाम् अभावः, तत्र अवग्रहादयः न कर्तव्याः। तत्र वैदिकेषु प्रयोगेषु क्वचित् विद्या हित्वा सत्पथि, तद् एतेनपि दत्तः, तद्दत्तं तदुदाहरणं किम् नाम तेन, नाम एतेन अधिकारेण, तत्त्वबोधिनिकारमेकं पश्यन्तु, तेन द्विगुणाकरणः इत्यादौ अवग्रहे दीर्घो न भवति। नाम अवग्रहः यदा भवति मध्ये तदा दीर्घविधानं न भवति इति। नाम संहिता एव अपेक्षिता। नाम इतः अग्रिमाणि यानि कार्याणि क्रियमाणानि सन्ति तेषु कार्येषु संहिता अपेक्षिता एव। संहिता यदि नास्ति, मध्ये क्वचित् अवग्रहादिकं श्रूयते, संहितायाः अभावः वर्तते, नाम अतिशयितः सन्निधिः यदि नास्ति, तर्हि इतः अग्रे उच्यमानानि कार्याणि न भविष्यन्ति, न भवति इति सूत्राशयम् उत्प्रेक्षयन्ति। नाम अस्य सूत्रस्य प्रयोजनं कथयन्ति। अधिकारोऽयमिति तेन विद्या हित्वा इति कश्चन प्रयोगः, इत्यादौ पदकाले द्व्यचोतस्तिङः इति दीर्घो न, नाम पदकालत्वेन यदा एतत् पठ्यते, नाम पदविभागत्वेन अथवा पदपाठत्वेन यदा पठ्यते अयं मन्त्रांशः, अथवा क्वचित् विद्यमानस्य कस्यचित् प्रसङ्गे कस्यचित् वाक्यस्य अंशः यदा पठ्यते तदा दीर्घो न भवति। कुतः? संहिता न भवति इति कृत्वा, संहिताभावात्। कुतः? तत्र अवग्रहः, मध्ये अवग्रहस्य तत्र पाठः क्रियते, अतः अवग्रहः नाम तदेव संहितायाः अभावविशेषः तत्र उच्यते। तर्हि इत्यादौ दीर्घो न इत्यादि प्रयोजनान्योह्यानि, नाम इमानि प्रयोजनानि तत्र अस्य अधिकारस्य उक्तानि, ऊह्यानि, नाम तेषाम् ऊहा कर्तव्या। अस्तु, भवतु। द्व्यचोतस्तिङः इति किं कथयति, अथवा तत्र कुतः तद् उदाहरणं, तत्तु द्व्यचोतस्तिङः इति सूत्रपठनसमये वयं स्पष्टीकरिष्यामः। सद्यः तु
इतः परं नाम संहितायाम् इति सूत्रं यद् अधुना अस्माभिः पठितम् इत्यतः आरभ्य अस्य पादस्य समाप्तिं यावत् यानि कार्याणि उच्यमानानि वर्तन्ते तानि सर्वाणि अपि कार्याणि संहितायां सत्यामेव भवन्ति इति अस्माभिः तत्र स्थापनीयं बुद्धौ। समीचीनं भवतु। इदानीम् अधिकारः ज्ञातः, ततः अग्रिमं सूत्रम् इदानीं पठनीयम्। अग्रिमं सूत्रं भवति, सूत्रं पठामि। करणे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य इति। अस्य एकवारं पदविभागं कुर्मः। कति पदानि अत्र वर्तन्ते। कर्णे इति एकं पदं सप्तम्यन्तं, लक्षणस्य इति षष्ठीविभक्तेः एकवचनं, ततः अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य इति एकं पदं षष्ठीविभक्तेः एकवचनान्तं। समीचीनम्। आम्, तर्हि अत्र अस्य पदस्य विग्रहः खलु ज्ञातव्यः अस्माभिः। तर्हि कथं विग्रहः कर्तव्यः? विग्रहः अवश्यं ग्राह्यः, अन्यथा स्पष्टता न भवति। विष्टश्च, अष्ट च, पञ्च च, मणिश्च, भिन्नश्च, छिन्नश्च, छिद्रश्च, स्रुवश्च, स्वस्तिकञ्च, तेषां समाहारद्वन्द्वः अत्र भवति। विष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकं। समीचीनम्। इति समाहारद्वन्द्वः साधितः खलु एतावता। ततः परं शृण्वन्तु। न विष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकम्, अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकम्। तस्य इदानीम् आदौ समाहारद्वन्द्वः कृतः खलु, ततः नै तत्पुरुषः कृतः। तस्य तस्य कस्य न आदौ तु कथं द्वितीयघट्टे कथं विगृहीतं? न विष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकं। किं सम्पद्यते? न लोपः भवति तत्र, न लोपो नयः इत्यनेन अ इति अवशिष्यते। नाम नया समासः वर्तते। केन? नञ् इत्यस्य समासः वर्तते। कस्य? विष्टाष्टं पञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकम् इति पदस्य। अतः समासे सति यथा न पुरुषः अपुरुषः इति भवति खलु, तद्वद् अत्रापि अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकम् इति सिद्ध्यति। तस्य अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य, एवं रीत्या अत्र अस्माभिः अस्य अर्थः नाम विग्रहः द्रष्टव्यः। समीचीनम्। आम्, तर्हि व्याख्यात्रा किमपि उच्यते वा? करणे लक्षणस्य दीर्घविधिः। अस्तु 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 अस्तु, आदौ मूले एव पश्यामः। करणशब्दे मूले सूत्रार्थं पश्यन्तु। करणशब्दे परे लक्षणवाचकस्य दीर्घः। नाम करणशब्दः यदा परतः भवति तदा लक्षणवाचकः यः वर्तते तस्य दीर्घः भवति। सः लक्षणवाचकः तु यः कोऽपि भवितुम् अर्हति, परन्तु लक्षणवाचकः सः कीदृशः स्यात्? लक्षणस्य इति पदमस्ति खलु सूत्रे, तत्र अवधानं कुर्वन्तु। लक्षणस्य इत्यस्य विशेषणं भवति किम्? अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य। नाम कीदृशस्य लक्षणस्य? अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य लक्षणस्य करणशब्दे परतः दीर्घः भवति। तदेव उक्तं, करणशब्दे परे लक्षणवाचकस्य दीर्घः भवति, परन्तु सः लक्षणवाचकशब्दः अविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकः स्यात्।
नाम एतेषां निषेधः कृतः अस्ति। नाम करणशब्दे परतः एते शब्दाः तत्र लक्षणवाचकाः न भवेयुः, अन्यः कश्चन यः कोऽपि भवितुम् अर्हति। अवगम्यते वा न वा? नाम करणशब्दे परतः एषः विष्टशब्दः नापेक्षितः, अष्टशब्दः नापेक्षितः, पञ्च इति शब्दः अपि लक्षणवाचकः नापेक्षितः करणशब्दे परतः। करणशब्दे परतः पूर्वपदं मणिशब्दः अपि नापेक्षितः लक्षणवाचकः, भिन्नशब्दः अपि नापेक्षितः, छिन्नशब्दः अपि नापेक्षितः, छिद्रशब्दः अपि नापेक्षितः, तत्र स्रुवशब्दः अपि नापेक्षितः, स्वस्तिकशब्दः अपि नापेक्षितः। नाम एतेषां सर्वेषां निषेधः कृतः। आम्, एतद्भिन्नाः ये सन्ति अन्ये लक्षणवाचकाः शब्दाः, ते यदि पूर्वपदत्वेन भवन्ति, पूर्वपदत्वेन अस्माकं सविधे लब्धाः भवन्ति, तर्हि तेषां दीर्घः भवति करणशब्दे परतः इति सूत्रस्य अर्थः। विशेषस्तु अग्रिमे पाठे अत्र अस्माभिः द्रक्ष्यते, तद्वयं अग्रिमे पाठे द्रक्ष्यामः। सद्यः अद्य तावत् अस्य सामान्येन सूत्रार्थः कृतः। अग्रिमे पाठे पुनः एकवारं सूत्रार्थस्य स्मरणं कृत्वा अग्रे अत्र उदाहरणेषु प्रवेक्ष्यामः। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्य पाठस्य, अस्य समासाश्रयविधिप्रकरणस्य तत्र 23 पाठः समाप्तिं गतः।